अथ श्रीभुवनेश्वरी त्रिशतिस्तोत्रम् ध्यानम् आद्यामशेषजननीमरविन्दयोनेः विष्णोः शिवस्य वपुः प्रतिपादयित्रीम् सृष्टिस्थितिक्षयकरीं जगतां त्रयाणाम् ध्याये हृदा विमलयान्वहमम्बिके त्वाम्। ॐ ह्रीङ्कारप्रणवाकार ह्रीङ्कारप्रणवात्मिका ह्रीङ्कारपीठमध्यस्था ह्रीङ्कारप्रणवार्थदा ह्रीङ्कारपद्मनिलया ह्रीङ्कारार्णवनाडिका ह्रीङ्कारभालतिलका ह्रीङ्कारमुखलोचना ह्रीङ्कारलोचनान्तस्था ह्रीङ्कारगृहदीपिका ह्रीङ्कारवक्त्ररसना ह्रीङ्कारतरुकोमला ह्रीङ्कारदन्तिनिलया ह्रीङ्कारशशिशीतला ह्रीङ्कारतुरगारूढा ह्रीङ्कारपुरवासिनी ह्रीङ्कारवनमध्यस्था ह्रीङ्कारवनकेसरी ह्रीङ्कारवनसञ्चारी ह्रीङ्कारवनकुञ्जरी ह्रीङ्कारशैलनिलया ह्रीङ्कारगृहवासिनी ह्रीङ्काररससारज्ञा ह्रीङ्कारकुचकञ्चुका ह्रीङ्कारनासाभरणा ह्रीङ्काराम्बुजचञ्चला ह्रीङ्कारनासिकाश्वासा ह्रीङ्कारकरकङ्कणा ह्रीङ्कारवृक्षकुसुमा ह्रीङ्कारतरुपल्लवा ह्रीङ्कारपुष्पसौरभ्या ह्रीङ्कारमणिभूषणा ह्रीङ्कारमन्त्रफलदा ह्रीङ्कारफलरूपिणी ह्रीङ्कारफलसारज्ञा ह्रीङ्कारगृहमङ्गला ह्रीङ्कारमेघसलिला ह्रीङ्काराम्बरनिर्मला ह्रीङ्कारमेरुनिलया ह्रीङ्कारजपमालिका ह्रीङ्कारहारपदका ह्रीङ्कारहारभूषणा ह्रीङ्कारहृदयान्तस्था ह्रीङ्कारार्णवमौक्तिका ह्रीङ्कारयज्ञनिलया ह्रीङ्कारहिमशैलजा ह्रीङ्कारमधुमाधुर्या ह्रीङ्कारभुवि संस्थिता ह्रीङ्कारदर्पणान्तस्था ह्रीङ्कारद्रुमवासिनी ह्रीङ्कारविद्रुमलता ह्रीङ्कारगृहवासिनी ह्रीङ्कारहृदयानन्दा ह्रीङ्काररससंस्थिता ह्रीङ्कारमुखलावण्या ह्रीङ्कारपदनूपुरा ह्रीङ्कारमञ्चशयना ह्रीङ्कारपदसञ्चरा ह्रीङ्कारनादश्रवणा ह्रीङ्कारशुकभाषिणी ह्रीङ्कारपादुकारूढा ह्रीङ्कारमृगलोचना ह्रीङ्काररथशिखरा ह्रीङ्कारपयसन्निधिः ह्रीङ्कारबिन्दुनादज्ञा ह्रीङ्काररथपट्टिका ह्रीङ्काररथसारथ्या ह्रीङ्काररथनिर्मिता ह्रीङ्कारपादविजया ह्रीङ्कारानलसंस्थिता ह्रीङ्कारजगदाधारा ह्रीङ्कारक्षितरक्षणा ह्रीङ्कारहेमप्रतिमा ह्रीङ्कारकरपङ्कजा ह्रीङ्कारज्ञानविज्ञाना ह्रीङ्कारशुकवाहना ह्रीङ्कारगात्रालङ्कारा ह्रीङ्कारमनुसिद्धिदा ह्रीङ्कारपञ्जरशुकी ह्रीङ्कारपरतत्परा ह्रीङ्कारजपसुप्रीता ह्रीङ्कारसदसस्थिता ह्रीङ्कारकूपसलिला ह्रीङ्कारमृगवाहना ह्रीङ्कारस्वर्गसोपाना ह्रीङ्कारभ्रूसुमध्यका ह्रीङ्कारमुक्ताफलदा ह्रीङ्कारोदकनिर्मला ह्रीङ्कारकिङ्किणीनादा ह्रीङ्कारकुसुमार्चिता ह्रीङ्कारकर्णिकासक्ता ह्रीङ्काराङ्गकयौवना ह्रीङ्कारमन्दिरान्तस्था ह्रीङ्कारमनुनिश्चला ह्रीङ्कारपुष्पभ्रमरा ह्रीङ्कारतरुशारिका ह्रीङ्कारकण्ठाभरणा ह्रीङ्कारज्ञानलोचना ह्रीङ्कारहंसगमना ह्रीङ्कारमणिदीतिका ह्रीङ्कारकनकाशोभा ह्रीङ्कारकमलार्चिता ह्रीङ्कारहिमशैलस्था ह्रीङ्कारक्षितिपालिनी ह्रीङ्कारतरुमूलस्था ह्रीङ्कारकमलेन्दिरा
ह्रीङ्कारमन्त्रसामर्थ्या ह्रीङ्कारगुणनिर्मला ह्रीङ्कारविद्याप्रकटा ह्रीङ्कारध्यानधारिणी ह्रीङ्कारगीतश्रवणा ह्रीङ्कारगिरिसंस्थिता ह्रीङ्कारविद्यासुभगा ह्रीङ्कारललनाशुभा ह्रीङ्कारविद्याश्रवणा ह्रीङ्कारविधिबोधना ह्रीङ्कारहस्तिगमना ह्रीङ्कारगजवाहना ह्रीङ्कारविद्यानिपुणा ह्रीङ्कारश्रुतिभाषिणी ह्रीङ्कारजयविजया ह्रीङ्कारजयकारिणी ह्रीङ्कारजङ्गमारूढा ह्रीङ्कारजयदायिनी ह्रीङ्कारपरतत्त्वज्ञा ह्रीङ्कारपरबोधिनी ह्रीङ्कारेन्द्रजालज्ञा ह्रीङ्कारकुतुकप्रिया ह्रीङ्कारागमशास्त्रज्ञा ह्रीङ्कारछान्दसस्वरा ह्रीङ्कारपरमानन्दा ह्रीङ्कारपटचित्रिका ह्रीङ्कारकर्णताटङ्का ह्रीङ्कारकरुणार्णवा ह्रीङ्कारक्रियासामर्थ्या ह्रीङ्कारक्रियाकारिणी ह्रीङ्कारतन्त्रचतुरा ह्रीङ्कारार्ध्वरदक्षिणा ह्रीङ्कारमानिकाहारा ह्रीङ्कारसुमुखस्मिता ह्रीङ्कारदेहनिलया ह्रीङ्कारस्तनमण्डिता ह्रीङ्कारबीजस्मरणा ह्रीङ्कारभ्रूविलासिनी ह्रीङ्कारपुस्तककरा ह्रीङ्कारधनवर्धिनी ह्रीङ्कारक्रियासन्तुष्टा ह्रीङ्कारक्रियासाक्षिणी ह्रीङ्कारवेदिकान्तस्था ह्रीङ्कारमकुटोज्ज्वला ह्रीङ्कारपवनावेगा ह्रीङ्कारपदरञ्जका ह्रीङ्कारधान्यविभवा ह्रीङ्कारभववैभवा ह्रीङ्कारवैभवोत्साहा ह्रीङ्कारभवरञ्जका ह्रीङ्कारयोगसन्तुष्टा ह्रीङ्कारयोगसंस्थिता ह्रीङ्कारभाग्यनिलया ह्रीङ्कारभाग्यदायिनी ह्रीङ्काररत्नसौवर्णा ह्रीङ्कारस्वर्णशृङ्खला ह्रीङ्कारशङ्खनादज्ञा ह्रीङ्कारशिखिवाहना ह्रीङ्कारपर्वतारूढा ह्रीङ्कारप्राणसाक्षिणी ह्रीङ्कारपर्वतान्तस्था ह्रीङ्कारपुरमध्यगा ह्रीङ्काररविमध्यस्था ह्रीङ्काराम्बरचन्द्रिका ह्रीङ्कारगगनाकारा ह्रीङ्कारव्योमतारका ह्रीङ्कारविश्वजननी ह्रीङ्कारपुरपालिनी ह्रीङ्कारविश्वनिलया ह्रीङ्कारेक्षुरसप्रिया ह्रीङ्कारविश्वमध्यस्था ह्रीङ्कारक्षितिमर्षिणी ह्रीङ्कारविश्वसान्निध्या ह्रीङ्कारस्वर्गवासिनी ह्रीङ्कारविश्वसारज्ञा ह्रीङ्कारलोकनिर्मिता ह्रीङ्कारविश्वसामर्थ्या ह्रीङ्कारवटवासिनी ह्रीङ्कारकुलसन्तुष्टा ह्रीङ्कारकुलनायिका ह्रीङ्कारकुलसान्निध्या ह्रीङ्कारकुलमोहिनी ह्रीङ्कारकुलतन्त्रज्ञा ह्रीङ्कारकुलरूपिणी ह्रीङ्कारकालिफलदा ह्रीङ्कारकुलसाक्षिणी ह्रीङ्कार अलिकापूर्णा ह्रीङ्कारकुलनिर्मिता ह्रीङ्कारकुलकर्मज्ञा ह्रीङ्कारनटनप्रिया ह्रीङ्कारमेघनिनादा ह्रीङ्कारकटिमेखला ह्रीङ्कारसच्चिदानन्द ह्रीङ्कारात्मस्वरूपिणी ह्रीङ्कारनिष्कलाकारा ह्रीङ्कारपरमात्मिका ह्रीङ्कारब्रह्मनिलया ह्रीङ्कारब्रह्मरूपिणी ह्रीङ्कारचित्तविमला ह्रीङ्कारश्रीमनोहरा ह्रीङ्कारपरमानन्दा ह्रीङ्कारज्ञानरूपिणी ह्रीङ्कारवेदपठना ह्रीङ्काराम्बोधिचन्द्रिका ह्रीङ्कारविहगावेगा ह्रीङ्काराचलनिश्चला ह्रीङ्कारद्वन्द्वनिर्द्वन्द्वा ह्रीङ्कारागमनिर्मला ह्रीङ्कारसङ्गनिस्सङ्गा ह्रीङ्काराचित्स्वरूपिणी ह्रीङ्कारसगुणाकारा ह्रीङ्कारसगुणोत्तमा ह्रीङ्कारागमसन्तुष्टा ह्रीङ्कारागमपूजिता ह्रीङ्कारागमनैपुण्या ह्रीङ्कारागमसाक्षिणी ह्रीङ्कारागमतत्त्वज्ञा ह्रीङ्कारागमवर्धिनी ह्रीङ्कारागममन्त्रस्था ह्रीङ्कारागमदायिनी
ह्रीङ्कारवामनिलया ह्रीङ्कारनिधिदायिनी ह्रीङ्कारवृक्षविहगा ह्रीङ्कारवृषवाहिनी ह्रीङ्कारजीवसायुज्या ह्रीङ्कारशरपञ्जरा ह्रीङ्कारमुक्तिसाम्राज्या ह्रीङ्कारेन्दुसमप्रभा ह्रीङ्कारतारकाहारा ह्रीङ्कारतरुवासिनी ह्रीङ्कारवेदतत्त्वज्ञा ह्रीङ्काराद्भुतवैभवा ह्रीङ्कारोपनिषद्वाक्या ह्रीङ्कारोपनिषत्श्रुता ह्रीङ्कारोपनिषत्सारा ह्रीङ्कारोपनिषत्स्तुता ह्रीङ्कारक्षेत्रनिलया ह्रीङ्कारक्षेत्रनिर्मिता ह्रीङ्कारक्षेत्रालङ्कारा ह्रीङ्कारक्षेत्रपालिनी ह्रीङ्कारस्वर्णबिम्बस्था ह्रीङ्कारस्वर्णभूषणा ह्रीङ्कारस्वर्णमकुटा ह्रीङ्कारस्वर्णविग्रहा ह्रीङ्कारान्दोलिकारूढा ह्रीङ्कारान्दोलिकाप्रिया ह्रीङ्कारशशिबिम्बस्था ह्रीङ्कारशशिभूषणा ह्रीङ्कारबिन्दुसन्तुष्टा ह्रीङ्कारामृतदायिनी ह्रीङ्कारबिन्दुनिलया ह्रीङ्कारामृतरूपिणी ह्रीङ्कारत्रिगुणाकारा ह्रीङ्कारत्रयलोचना ह्रीङ्कारत्रयनामस्था ह्रीङ्कारत्रिदिवेश्वरी ह्रीङ्कारमध्यनिलया ह्रीङ्काराक्षरनिर्मिता ह्रीङ्काराक्षरमन्त्रज्ञा ह्रीङ्काराक्षरसाक्षिणी ह्रीङ्काराक्षरसंयुक्ता ह्रीङ्काराक्षररूपिणी ह्रीङ्काराक्षरसारज्ञा ह्रीङ्काराक्षरवर्धिनी ह्रीङ्काराक्षरनामान्तस्था ह्रीङ्काराक्षरकारिणी ह्रीङ्काराक्षरसन्तुष्टा ह्रीङ्काराक्षरमालिका ह्रीङ्कारज्योतिषप्रज्ञा ह्रीङ्कारज्योतिरूपिणी ह्रीङ्कारऋक्स्वरूपज्ञा ह्रीङ्कारयजुषिप्रिया ह्रीङ्कारसामश्रवणा ह्रीङ्काराथर्वणात्मिका ह्रीङ्कारोत्पलवेदज्ञा ह्रीङ्कारप्रणवात्मिका ह्रीङ्कारकोशनिलया ह्रीङ्कारादर्शबिम्बिका ह्रीङ्कारमणिदीप्तार्चिः ह्रीङ्कारमधुरेश्वरी ह्रीङ्कारशब्दश्रवणा ह्रीङ्कारार्थविचारिणी ह्रीङ्कारतर्कवादज्ञा ह्रीङ्कारकवचान्विता ह्रीङ्कारयोगसारज्ञा ह्रीङ्कारप्राणनायिका ह्रीङ्कारप्रलयाकारा ह्रीङ्कारपरमुक्तिदा ह्रीङ्कारराजमातङ्गी ह्रीङ्कारललिताम्बिका ह्रीङ्कारतारकब्रह्म ह्रीङ्कारपरसौख्यदा ह्रीङ्कारभुवनाम्बिका ह्रीङ्कारभुवनेश्वरी इति श्रीभुवनेश्वरी त्रिशतिस्तोत्रं सम्पूर्णम्।